अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। बिहार विधानसभा निर्वाचन सम्बद्धाः परिणामाः अद्य भवेयुः प्रकाशिताः। सुदृढसुरक्षा पुरस्सरम् 38 संख्याकानां जनपदानां 46 संख्याकेषु मतगणना केन्द्रेषु प्रातः 8 वादने समारब्धा स्यात् मतगणना। प्रैषपेटिका धृतया मतदानाङ्क परिगणनया समारभेत मतगणना। कः संघटयेत् प्रशासनं बिहारराज्ये इति प्रश्नः। राष्ट्रीय जनतान्त्रिक संयुत्या सह महासंयुत्या अपि प्रकाशितानि बहुमतख्यापकानि दृढवक्तव्यानि। दिल्ली विस्फोटाक्रमणस्य अनन्तरम् अन्वेषणाभिकरणानि इतोपि सावधानानि। रेलस्थात्रेषु मेट्रो रेलस्थानकेषु विमानपत्तनेषु अथ जनसम्मर्दसमन्वितेषु स्थलेषु आपणेषु अपि विशेषदृष्टिः। तावत् दिल्ल्यारक्षिबलेन यात्रिभ्यः प्रकाशिताः विशेषपरामर्शाः। परिवर्तमाना अस्ति ऋतुगता स्थितिः। पूर्वोत्तरवर्ति भारते निहार समन्वितेन शीतेन समं शैत्यप्रकोपस्य समेधनपरम् अनुमानम्। तावत् केरलराज्याय अथ अन्येभ्यः अपि क्षेत्रेभ्यः प्रकाशितं गता अतिवृष्टिपरा सञ्चेतना। अथ क्रीडावार्तासु भारत दक्षिणाफ्रीकादलयोः मध्ये क्रिकेट निकषस्पर्धाद्वयात्मिक्याः प्रतियोगितायाः प्रथमा स्पर्धा अद्य कोलकातास्थिते ईडन् गार्डन्स् इत्याख्ये क्रीडाङ्गणे शुभमन् गिल् इत्येतस्य नेतृत्वे स्पर्धार्थं सर्वथा अस्ति सज्जं भारतीयं दलम्। साम्प्रतं वार्ताः विस्तृतीकृताः। बिहार विधानसभा निर्वाचन सम्बद्धा मतगणना अद्य प्रातः 8 वादनात् समारभते। बिहार राज्यस्य 38 संख्याकानां जनपदानां 46 संख्याकेषु मतगणना केन्द्रेषु मतगणना एषा आयोजिता स्यात्। अवधेयास्पदमस्ति यत् राज्ये 43,200 संख्याकेभ्यः निर्वाचनक्षेत्रेभ्यः मतदानं चरणद्वये समाचरितमासीत्। तावत् मतगणनाम् अभिलक्ष्य सर्वेषु मतदानकेन्द्रेषु मतदानयन्त्राणां सुरक्षायै त्रिस्तरीया सुदृढाः सुरक्षाव्यवस्थाः प्रकल्पिताः सन्ति। अत्रान्तरे बिहारराज्ये कः प्रशासनं संघटयेत् इति प्रश्नः अस्ति। राष्ट्रीयजनतान्त्रिकसंयुत्या सह महासंयुत्या अपि तावत् स्वबहुमतख्यापकानि दृढवक्तव्यानि प्रकाशितानि सन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या बोत्स्वानादेशस्य प्रवासक्रमे ह्यः तत्र निवसन्तं भारतीयसमुदायं सम्बोधितवती। असौ उक्तवती यत् बोत्स्वानादेशे निवसद्भिः भारतीयसमुदायस्य जनैः स्वीयेन श्रमेण सम्बद्धैः सामाजिककार्यैः च द्वयोः देशयोः सम्बन्धः दृढतरः विहितः इति। आपकी मेहनत, ईमानदारी और समर्थन ने आपको बोत्स्वाना समाज में सम्मान और स्नेह दिलाया है। साथ ही आपने स्थानीय रोजगार और कौशल विकास में भी महत्वपूर्ण भूमिका निभाई है। मैं आप सभी को भारत के गौरवशाली प्रतिनिधि होने के लिए भी बहुत बहुत बधाई देती हूँ। आपकी सामाजिक सेवा और परोपकार की भावना प्रशंसनीय है। राष्ट्रपतिपदासीना मुर्मुवर्या मानवसंसाधनगतं विकासं देशद्वयार्थं महत्वपूर्णं प्रतिपादितवती। असौ निरूपितवती यत् भारतं बोत्स्वानादेशः च साम्प्रतम् आङ्किकीयक्षेत्रे शिक्षा वाणिज्यादिषु अनेकक्षेत्रेषु अपि सहभागितापुरस्सरं निरन्तरं विस्तारं कुरुतः इति। ह्यूमन रिसोर्स डेवलपमेंट हमारे सहयोग का एक मजबूत स्तंभ है। भारत की आईटेक और आईसीसीआर योजनाओं के अंतर्गत अनेक बोत्स्वाना नागरिकों ने भारत में प्रशिक्षण प्राप्त किया है। ये आज बोत्स्वाना के विकास में अग्रणी भूमिका निभा रहे हैं। ये हमारे संबंधों की गहराई का प्रमाण है। भारत और बोत्स्वाना डायमंड सेक्टर में भी घनिष्ठ साझेदार है
और हम टेक्नोलॉजी, डिफेंस तथा डिजिटल कनेक्टिविटी जैसे नए क्षेत्रों में भी सहयोग बढ़ा रहे हैं। दिल्ली विस्फोटाक्रमणस्य अनन्तरम् अन्वेषणाभिकरणानि साम्प्रतम् इतोपि सावधानानि जागरूकाणि च जातानि सन्ति। एतदनु रेलस्थात्रेषु, मेट्रो रेलस्थानकेषु, विमानपत्तनेषु अथ जनसम्मर्दसमन्वितेषु स्थलेषु, आपणेषु अपि अन्वीक्षणाभिकरणानां विशेषदृष्टिः अस्ति। अत्र क्रमे सुरक्षास्थितिं निध्याय दिल्ल्यारक्षिबलेन यात्रिभ्यः अवश्यम् अनुपालनीयाः आवश्यकाः परामर्शाः प्रकाशिताः सन्ति। यत्र स्पष्टीकृतं यत् यात्रिणः रेलस्थात्रेषु, मेट्रो स्थानकेषु, विमानपत्तनेषु च निर्धारितसमयात् प्रागेव प्राप्नुवन्तु इति। वैश्विक वन्यजीव संरक्षण संबद्धस्य ऐतिहासिकपदक्षेपस्य अनुगुणं बोत्स्वानादेशेन ह्यः 8 चित्रकाः भारताय समर्पिताः। एवं 8 संख्याकचित्रकसमर्पणं द्वयोः देशयोः मध्यगतायाः गहनमैत्र्याः प्रतीकभूतम् उच्यमानमस्ति। वस्तुतः बोत्स्वाना देशस्य गबोरोन् क्षेत्रस्य समीपे मोकोलोडी प्रकृति संरक्षण क्षेत्रे आयोजिते समारोहे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अथ बोत्स्वाना देशस्य राष्ट्रपतिः डूमा बोको इत्यसौ च उपस्थितौ आस्ताम्। ध्यातव्यमस्ति यत् 2050-19तमे एव वर्षे भारते विलुप्तिं प्राप्तायाः चित्रकप्रजातेः पुनरपि स्थापनोद्देश्येन सह चित्रकपरियोजनायाः अन्तर्गतं भारतं स्वके कुनो इत्याख्ये वन्यजीवाभयारण्यक्षेत्रे पूर्वमेव 26 संख्याकान् चित्रकान् परिपालयदस्ति। तावत् बोत्स्वानादेशपक्षतः चित्रकप्रदानपरः पदक्षेपविशेषः एषः भारते पुनरपि एतद्वन्यजीवस्थापनप्रयासक्रमे महत्त्वपूर्णां भूमिकां निर्वहेत् इति सबलं प्रतिपाद्यमानमस्ति। हरियाणाराज्यस्य फरीदाबादस्थितस्य अल्फलाह इत्येतस्य विश्वविद्यालयस्य विश्वविद्यालयगता सदस्यता मान्यता च भारतीयविश्वविद्यालयसङ्घेन स्थगिता अस्ति। भारतीयविश्वविद्यालयसङ्घेन स्पष्टीकृतं यत् अन्वीक्षणसम्पूर्तेः परमेव विश्वविद्यालयस्य एतस्य सदस्यता सर्वथा निरस्ता आहुस्वित् प्रत्यावर्तिता स्यात् इति। ध्यातव्यमस्ति यत् दिल्ली विस्फोटाक्रमणप्रकरणस्य मुख्याः 3 संदिग्धाः आरोपिणः एतेन विश्वविद्यालयेन एव सम्बद्धाः सन्ति। इतः पूर्वं राष्ट्रियमूल्याङ्कनप्रत्यायनपरिषदा फरीदाबादस्थिताय अल्फलाह इत्येतस्मै विश्वविद्यालयाय कारणम् उच्यताम् इत्येवं विनिर्दिश्य प्रश्नः कृतः आसीत्। अल्फलाह इत्येतस्य विश्वविद्यालयस्य वेबफलके अनुचितमान्यताप्रदर्शनार्थम् एवं विनिर्दिष्टमासीत्। अवधेयास्पदमस्ति यत् एषः विश्वविद्यालयः दिल्ली विस्फोटप्रकरणम् अभिलक्ष्य अन्वीक्षणक्रमे अस्ति। अधिकारिभिः सूचितं यत् नैक इत्येतेन मानाङ्कनप्रदानाय अधिकृतेन अभिकरणेन अल्फलाह इत्यसौ विश्वविद्यालयः परिपृष्टः आसीत्। विनैव मान्यताम् एषः विश्वविद्यालयः कथं स्वीये वेबपटले मान्यताप्रदानपरां सूचनां प्रकाशयति इति। अत्रान्तरे राष्ट्रियमूल्याङ्कनप्रत्यायनपरिषदा विश्वविद्यालयः निर्दिष्टः यत् असौ स्वीयसर्वेभ्यः अपि सार्वजनिकविवरणेभ्यः नैक इत्येतेन सम्बद्धाः मान्यताप्रदानपराः सकलाः सूचनाः अपसारयेत्। संयुक्तराष्ट्रमानवाधिकारपरिषदा दक्षिणसूडानदेशस्य साम्प्रतिकस्थितिविषये आपत्कालिकम् उपवेशनं विधातुं विनिर्णीतमस्ति। नवम्बर् मासस्य 14 दिनाङ्के नाम अद्य एतदुपवेशनं समायोजितं भवेत्। अवधातव्यमस्ति यत् एतत् समुपवेशनम् अल्-फाशिर् नगरे जातं नरसंहारं, मानवाधिकारोल्लङ्घनं च अवलम्ब्य समाचरितं स्यात्। वस्तुतः चिरादेव रैपिड सपोर्ट फोर्सेज इत्याख्या विद्रोहिशक्तिः दक्षिणसूडानसैन्यशक्तेः अन्तिमसैन्यस्थले अल्-फाशिर् नगरे नियन्त्रणं विहितवती। तावत् गत सार्ध-द्विवर्षावधौ सूडानदेशे जायमानस्य गृहयुद्धस्य क्रमे एषा घटना महत्त्वपूर्णा प्रोच्यमाना। अल्-फाशिर् नगरे नियन्त्रणात् पश्चात् तत्रत्य नेतृत्वार्थं रैपिड सपोर्ट फोर्सेज इत्याख्या विद्रोहिशक्तिः इदानीं दक्षिणसूडानदेशस्य चतुर्थांशभागे स्वनियन्त्रणं स्थापितवती। अतएव वैश्विकसमुदायः एतत्कालं तत्र हस्तक्षेपस्य पक्षे अस्ति। एतन्मध्ये यद्यपि ब्रिटेन्, आयर्लैण्ड्, जर्मनी, नीदरलैण्ड्, नॉर्वे इत्येतेषां देशानां नेतृत्वे हस्तक्षेपपरस्य प्रस्तावस्य एतस्य समर्थनं 50 अपि अधिकदेशैः विहितं, तथापि दक्षिणसूडानप्रशासनं वैश्विकसमुदायाश्रितम् अन्वेषणं, निरीक्षणं च अवलम्ब्य स्वीयाम् आपत्तिं प्रकटितवदस्ति। साम्प्रतं ऋतुगता स्थितिः परिवर्तमाना दृश्यमाना।
इति तावत् निध्याय ऋतुविज्ञानविभागेन पूर्वोत्तरवर्तिभारते निहारसमन्वितेन शीतेन समं शैत्यप्रकोपस्य समेधनपरं प्रबलमनुमानं प्रकटितमस्ति। एतेन सममेव केरलराज्याय अथ अन्येभ्यः अपि क्षेत्रेभ्यः अतिवृष्टिपरा सञ्चेतना अपि प्रकाशितं गता अस्ति। ऐषमः खेलो इंडिया यूनिवर्सिटी गेम्स इत्याख्यस्य प्रतियोगिताविशेषस्य प्रतीकचिह्नस्य शुभङ्करस्य गीतस्य प्रकाशदीपस्य युतकस्य च अनावरणं सद्यः एव जयपुरस्य ऐतिहासिके आमेरदुर्गे जातम्। आयोजनस्य एतस्य आध्यक्षं निर्वहन् राजस्थानस्य क्रीडामन्त्री कर्नल राज्यवर्धन सिंह राठौर इत्यसौ अवदत् यत् एतस्य प्रतियोगिताविशेषस्य आरम्भः पुनरपि युवजनानां स्वप्नान् इतोपि समक्षमानयेत्। एतस्मिन् क्रमे राजस्थानस्य जयपुर, उदयपुर, जोधपुर, कोटा, अजमेर, भरतपुर, बीकानेर इत्येतेषु 7 नगरेषु ऐषमः खेलो इंडिया यूनिवर्सिटीज़ गेम्स् इत्येतस्य आयोजनं जायमानमस्ति। अत्र प्रतियोगितायां देशस्य 200 विश्वविद्यालयानां प्रायः 7,000 संख्याकाः क्रीडकाः 24 क्रीडाप्रकारेषु भागं गृह्णन्तः सन्ति। भारत दक्षिण अफ्रीका देशयोः मध्ये क्रिकेट क्रीडायाः निकषशृङ्खला अद्य प्रभृति समारभेत। ध्यातव्यमस्ति यत् एतस्यां निकषशृङ्खलायां 2 स्पर्धे क्रीडिते स्याताम्। अद्य तावत् प्रथमा निकषस्पर्धा कोलकाता नगरस्य प्रसिद्धे एडन् गार्डन्स् इत्येतस्मिन् क्रीडाङ्गणे आरभते। एतेन सह एव वार्ता संस्करणम् एतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।